ॐ जितन्ते पुण्डरीकाक्ष ॐ जितन्ते पुण्डरीकाक्ष ॐ जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावना नमस्ते विश्वभावना नमस्ते विश्वभावना नमस्तेऽस्तु हृषीकेशः नमस्तेऽस्तु ऋषिकेशः नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज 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 देवानां दानवानां च देवानां दानवानां च देवानां दानवानां च सामान्यमधिदैवतम् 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 सर्वदा चरणद्वन्द्वम् सर्वदा चरणद्वन्द्वम् सर्वदा चरणद्वन्द्वम् व्रजामि शरणं तव व्रजामि शरणं तव व्रजामि शरणं तव एकस्त्वमसि लोकस्य एकस्त्वमसि लोकस्य एकस्त्वमसि लोकस्य स्रष्टा संहारकस्तथा स्रष्टा संहारकस्तथा स्रष्टा संहारकस्तथा अध्यक्षश्चानुमन्ता च अध्यक्षस्ताचाणुमन्ता च अध्यक्षस्ताचाणुमन्ता च गुणमाया समावृतः गुणमाया समावृतः गुणमाया समावृतः संसारसागरं घोरम् संसारसागरं घोरम् संसारसागरं घोरम् अनन्तक्लेशभाजनम् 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 त्वामेव शरणं प्राप्य त्वामेव शरणं प्राप्य त्वामेव शरणं प्राप्य निस्तरन्ति मनीषिणः निस्तरन्ति मनीषिणः निस्तरन्ति मनीषिणः न ते रूपं न चाकारो न ते रूपं न चाकारो न ते रूपं न चाकारो नायुधानि न चास्पदम् नायुधानि न चास्पदम् नायुधानि न चास्पदम् तथापि पुरुषाकारो तथापि पुरुषाकारो तथापि पुरुषाकारो भक्तानां त्वं प्रकाशसे भक्तानां त्वं प्रकाशसे भक्तानां त्वं प्रकाशसे नैव किञ्चित् परोक्षन्ते नैव किञ्चित् परोक्षन्ते नैव किञ्चित् परोक्षन्ते प्रत्यक्षोऽसि न कस्यचित् प्रत्यक्षोऽसि न कस्यचित् प्रत्यक्षोऽसि न कस्यचित् नैव किञ्चिदसिद्धन्ते नैव किञ्चिदसिद्धन्ते नैव किञ्चिदसिद्धन्ते न च सिद्धोऽसि कस्यचित् न च सिद्धोऽसि कस्यचित् न च सिद्धोऽसि कस्यचित् कार्याणां कारणं पूर्वम् कार्याणां कारणं पूर्वं कार्याणां कारणं पूर्वं वचसां वाच्यमुत्तमम् वचसां वाच्यमुत्तमम् वचसां वाच्यमुत्तमम् योगानां परमां सिद्धिम् योगानां परमां सिद्धिं योगानां परमां सिद्धिं
परमं ते पदं विदुः परमं ते पदं विदुः परमं ते पदं विदुः अहं भीतोऽस्मि देवेश अहं भीतोऽस्मि देवेश अहं भीतोऽस्मि देवेश संसारेऽस्मिन् भयावहे संसारेऽस्मिन् भयावहे संसारेऽस्मिन् भयावहे पाहि मां पुण्डरीकाक्ष पाहि मां पुण्डरीकाक्ष पाहि मां पुण्डरीकाक्ष न जाने शरणं परम् न जाने शरणं परम् न जाने शरणं परम् कालेष्वपि च सर्वेषु कालेष्वपि च सर्वेषु कालेष्वपि च सर्वेषु दिक्षु सर्वासु चाच्युत दिक्षु सर्वासु चाच्युत दिक्षु सर्वासु चाच्युत शरीरे च गतौ चापि शरीरे च गतौ चापि शरीरे च गतौ चापि वर्तते मे महद्भयम् वर्तते मे महद्भयम् वर्तते मे महद्भयम् त्वत्पादकमलात् अन्यत्र त्वत्पाद त्वत्पादकमलात् अन्यत् त्वत्पादकमलात् अन्यत् त्वत्पादकमलात् अन्यत् न मे जन्मान्तरेष्वपि न मे जन्मान्तरेष्वपि न मे जन्मान्तरेष्वपि निमित्तं कुशलस्यास्ति निमित्तं कुशलस्यास्ति निमित्तं कुशलस्यास्ति येन गच्छामि सद्गतिम् येन गच्छामि सद्गतिम् येन गच्छामि सद्गतिम् विज्ञानं यदिदं प्राप्तम् विज्ञानं यदिदं प्राप्तं विज्ञानं यदिदं प्राप्तं यदिदं स्थानमार्जितम् यदिदं स्थानमार्जितं यदिदं स्थानमार्जितं जन्मान्तरेऽपि मे देव जन्मान्तरेऽपि मे देव जन्मान्तरेऽपि मे देव मा भूत्तस्य परीक्षयः मा भूत्तस्य परीक्षयः मा भूत्तस्य परीक्षयः दुर्गतावपि जातायां दुर्गतावपि जातायां दुर्गतावपि जातायां त्वद्गतो मे मनोरथः त्वद्गतो मे मनोरथः त्वद्गतो मे मनोरथः यदि नाशं न विन्देत यदि नाशं न विन्देत यदि नाशं न विन्देत तावतास्मि कृती सदा तावतास्मि कृती सदा तावतास्मि कृती सदा न कामकलुषं चित्तम् न कामकलुषं चित्तं न कामकलुषं चित्तं मम ते पादयोः स्थितम् मम ते पादयोस्थितं मम ते पादयोस्थितं कामये वैष्णवत्वं तु कामये वैष्णवत्वं तु कामये वैष्णवत्वं तु सर्वजन्मसु केवलम् सर्वजन्मसु केवलम् सर्वजन्मसु केवलम् इत्येवमनया स्तुत्या इत्येवमनया स्तुत्या इत्येवमनया स्तुत्या स्तुत्वा देवं दिने दिने स्तुत्वा देवं दिने दिने
स्तुत्वा देवं दिने दिने ஒரு நிமிஷம் அடி. किङ्करोऽस्मीति चात्मानं किङ्करोऽस्मीति चात्मानं किङ्करोऽस्मीति चात्मानं देवायैवं निवेदयेत् देवायैवं निवेदयेत् देवायैवं निवेदयेत् सर्वेषु देशकालेषु सर्वेषु देशकालेषु सर्वेषु देशकालेषु सर्वावस्थासु चाच्युत सर्वावस्थासु चाच्युत सर्वावस्थासु चाच्युत किङ्करोऽस्मि हृषीकेशः किङ्करोऽस्मि हृषीकेशः किङ्करोऽस्मि हृषीकेशः भूयो भूयोऽस्मि किङ्करः भूयो भूयोऽस्मि किङ्करः भूयो भूयोऽस्मि किङ्करः यच्छापराधं कृतवान् यच्चापराधं कृतवान् यच्चापराधं कृतवान् अज्ञानात् पुरुषोत्तम अज्ञानात् पुरुषोत्तम अज्ञानात् पुरुषोत्तम मद्भक्त इति देवेश मद्भक्त इति देवेश मद्भक्त इति देवेश तत्सर्वं क्षन्तुमर्हसि तत्सर्वं क्षन्तुमर्हसि तत्सर्वं क्षन्तुमर्हसि अहङ्कारार्थकामेषु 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 प्रीतिरद्यैव नश्यतु प्रीतिरध्यैव नश्यतु प्रीतिरध्यैव नश्यतु त्वां प्रपन्नस्य मे देव त्वां प्रपन्नस्य मे देव त्वां प्रपन्नस्य मे देव वर्धतां श्रीमति त्वयि वर्धतां श्रीमति त्वयि वर्धतां श्रीमति त्वयि क्वाहम् अत्यन्तदुर्बुद्धिः क्वाहम् अत्यन्तदुर्बुद्धिः क्वाहम् अत्यन्तदुर्बुद्धिः क्वचात्महितवीक्षणम् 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 यद्धितं मम देवेश यद्धितं मम देवेश यद्धितं मम देवेश तदा ज्ञापय माधव तदा ज्ञापय माधव तदा ज्ञापय माधव सोऽहं ते देवदेवेश सोऽहं ते देवदेवेश सोऽहं ते देवदेवेश नार्चनादौ स्तुतौ न च नार्चनादौ स्तुतौ न च नार्चनादौ स्तुतौ न च सामर्थ्यवान् कृपामात्रम् सामर्थ्यवान् कृपामात्रम् सामर्थ्यवान् कृपामात्रम् मनोवृत्तिः प्रसीद मे अनोवृत्तिप्रसीद मे अनोवृत्तिप्रसीद मे मनोवृत्तिः प्रसीद मे मनोवृत्तिप्रसीद मे मनोवृत्तिप्रसीद मे उपचारापदेशेन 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 कृतानहरहर्मया कृतानहरहर्मया कृतानहरहर्मया
अपचाराणि मान् सर्वान् अपचाराणि मान् सर्वान् अपचाराणि मान् सर्वान् क्षमस्व पुरुषोत्तम क्षमस्व पुरुषोत्तम क्षमस्व पुरुषोत्तम சந்தோஷம். இதுதான் முதல் ஜிதந்தா ஸ்தோத்திரம், 20 ஸ்லோகம். ஆம். அடுத்தது இருக்கு அது மாதிரி 6 ஜிதந்தா. அதுல ஒவ்வொன்றும் ஒரு ஒரு விசேஷமான ஸ்லோகங்கள். அதனால இதெல்லாம் அவசியம் தெரிஞ்சுக்க வேண்டியது. சொல்லிட்டு தான் உள்ளேயே நம்ம பெருமாள் சன்னதியில ஆரம்பத்துல திருவாராதனத்துக்கு இது முக்கியம். நல்லதடியே, சந்தோஷம். சரி.